दसवीं कक्षा राम पठानी। अस्मिन् महामारी कोविड-19 समय पिता विदेश अस्ति, पुत्रः स्वदेश अस्ति। तयोर मध्ये दूरवाण्यं वीडियो कॉल द्वारा वार्तालापं कथं भवति इति। अस्माकं विद्यालयस्य छात्रः श्रीपादः अभिनयं पुरुषुरं दर्शयति। आगच्छन्तु पश्यामः। हे श्रीपाद, कथम अस्ति? श्रोतुं शक्नोषि वा? हे जनक, सुप्रभातम्। श्रोतुं शक्नोमि। अहं सम्यक् अस्मि। भवान् कथम् अस्ति? अहमपि कुशलिनः एव। भवान् कदा उत्थितवान्? कार्यं समाप्तं वा? अद्य किं पाकं कर्तुम् इच्छति? आम्, समाप्तम्। किमपि ओदनम्? क्वथितं वा करोमि, चिन्ता मास्तु। पूर्वं मया सह वासं कृतवान्, इदानीं तु दूरदेशे इस्रेल् देशे वसति, अत एव पृच्छामि। अग्रे वदतु, गृहे सर्वे कथं सन्ति? गृहे सर्वे कुशलिनः एव। इदानीं भारतदेशे सर्वत्र व्याधिः अस्ति, तेनैव कारणेन वयं सर्वे गृहस्य अन्ते एव स्मः। पूर्वजन्मपुण्येन एतावत् पर्यन्तं सुरक्षिताः स्मः। भवान् कथम् अस्ति? इस्रेल् देशे व्याधिः कथम् अस्ति? भवान् सुरक्षितः किल? अहमपि सुरक्षिता एव अस्मि। अत्रापि व्याधिनः पीडिताः जनः अधिकाः आसन्। इस्रेल् सर्वकारेण कठोरनियमेन स्थितिः सम्यक् अस्ति। उत्तमम् उत्तमम्। सर्वकारेण किं करणीयं, किं च न करणीयम् इति उक्तवन्तः वा? ला ला ला। तथा न मां कथया। एकस्मिन् चषके क्षीरम्, अपरस्मिन् भवतु ब्रू। किञ्चित् योजय शर्करां, ततः कुरु सम्मिश्रणम्। चषकात् चषकं परिवर्तय, आस्वादय स्वादु काफी, तच्च स्वादु काफी। अद्भुतं प्रियभर्तः, बहु सम्यक् कृतम् अस्ति। अहं न, आवां ब्रू इन्स्टेण्ट् ददाति स्वादिष्टं रुचिं। कुर्वन्तु तत्र अत्र। आम्, नियमाः प्रकटितवन्तः। अहं वदामि, भवान् अपि शृणोतु। पठतु पठतु। प्रथमनियमः, आवश्यकं विना बहिः न गन्तव्यम्। द्वितीयनियमः, हस्तेन मुखस्पर्शनं न करणीयम्। आम्, सत्यं सत्यम्। मुखस्पर्शनात् पूर्वं, भोजनात् पूर्वं च हस्तप्रक्षालनं करणीयम्। बहिः गमनागमनसमये मुखावरणं विना न गन्तव्यम्। मुखावरणम् इत्युक्ते? मुखावरणम् इत्युक्ते मास्क् इति। हस्तपादौ च सम्यक् प्रक्षालनं कृत्वा एव पुनः गृहस्य अन्ते एव गमनीयम्। अस्तु अस्तु। परपुरुषाणां स्पर्शनं निषिद्धः। गृहे स्थित्वा एव अन्तर्जालस्य उपयोगेन कार्यालयस्य अथवा विद्यालयस्य कार्याणि करणीयानि। उत्तममस्ति नियमः। अत्रापि तादृशाः एव नियमाः सन्ति। यदि वयं सर्वे मिलित्वा सर्वान् नियमान् पालयामः चेत् शीघ्रमेव कोरोना व्याधिना बहिः आगच्छामः, पुनः सुखेन जीवामः। आम्, सत्यमेव। अस्तु अस्तु। इदानीं किञ्चित् कार्यालयस्य कार्यमस्ति, कार्यालयं प्रति गन्तव्यम्, अनन्तरं मिलावः। बहिः गच्छति वा? मुखावरणं धरतु, हस्तकोशं धरतु, जागरूकः भवतु, अनन्तरं पिता पिता तिष्ठतु तिष्ठतु, पुनः आरम्भं न करोतु। अहं सर्वं जानामि, चिन्ता मास्तु। भवानपि जागरूकः भवतु। इदानीं सभां त्यजामि, सायङ्काले मिलावः। हरि ओं, नमस्ते।